ओम मुनित्रयं नमस्कृत्य सूक्तैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु शैक्षिकप्रकरणे स्मः। अस्य प्रकरणस्य अस्माकं क्रमे त्रयोविंशः पाठः गतपाठः प्रवृत्तः। तस्मिन् त्रयोविंशे पाठे सर्वादौ वयं तत्र सूत्रं पठितवन्तः। तत्र भवः इति तत्र सप्तम्यन्तात् शब्दात् तत्र भवः इत्यस्मिन् अर्थे यथा विहितं प्रत्ययाः भवन्ति। सृग्ने भवः स्रौघ्नः इति रूपं पठितम्। एवमेव राष्ट्रे भवः राष्ट्रियः इति च रूपं पठितम्। ततः दिगादिभ्यो यत् इति सूत्रं पठितं। तत्र दिगादिगणे पठिताः शब्दाः दृष्टाः। तेभ्यः शब्देभ्यः यत् इति प्रत्ययो भवति। दिशि भवं दिश्यं, वर्गे भवं वर्ग्यम् इति उदाहरणं तत्र साधितम्। तदनन्तरं शरीरावयवाच्च इति सूत्रं दृष्टं। शरीरावयववाचकः कश्चन शब्दः, तस्मादपि तत्र भवः इत्यस्मिन् अर्थे तत्र यत् इति प्रत्ययः भवति। तत्र कण्ठे भवं कण्ठ्यं, दन्ते भवं दन्त्यं, कण्ठे भवं कण्ठ्यम् इति उदाहरणद्वयं साधितम्। ततः तत्र भवार्थप्रसङ्गे उभयपदवृद्धिविधानं पठितं प्राचां नगरान्ते इत्यनेन सूत्रेण। प्राचां देशे नगरान्ते अङ्गे पूर्वपदस्य उत्तरपदस्य च अचाम् आदेः अचः वृद्धिः भवति नीति नितिकिति च प्रत्यये परतः इति तस्य सूत्रस्य उदाहरणम् अस्माभिः दृष्टम्। अर्थः दृष्टः। उदाहरणं तु सिंहनगरे भवः सौह्मनगरः, पुण्ड्रनगरे भवः पौण्ड्रनगरः इति उदाहरणद्वयं साधितम्। तत्रैव प्रत्युदाहरणं दृष्टं। प्राचाम् इति किं, मद्रनगरम् उदक्षु, तस्मिन् मद्रनगरे भवः माद्रनगरः इति उदाहरणं तत्र प्रत्युदाहरणं दृष्टम्। तत्र उभयपदादिवृद्धिर्न भवति, तत्र पूर्वपदादिवृद्धिरेव भवति। ततः परं जङ्गलधेनुवलजान्तस्य विभाषितमुत्तरम् इति सूत्रं दृष्टं। तस्य च अर्थः जङ्गलाद्यन्तस्य अङ्गस्य तत्र पूर्वपदस्य अचाम् आदेः वृद्धिः भवति, उत्तरपदस्य तु वा अर्थात् विकल्पेन वृद्धिः भवति इति सूत्रस्य अर्थः दृष्टः। तत्र कुरुजङ्गले भवं कौरुजङ्गलम् अथवा कौरुजाङ्गलम् इत्युदाहरणद्वयं विकल्पेन, पुनः वैश्वधैनवम् अर्थात् विश्वधेन्वां भवं वैश्वधेनवम् इति रूपद्वयं भवति। वलजान्तस्य तु सौवर्णवालजम् इति रूपद्वयं दृष्टम्। तदनन्तरम् अग्रिमं सूत्रम् अस्माभिः पठितं धृतिकुक्षिकरशिवस्त्यस्य हेर्ढञ् इति। तत्र धृति, कुक्षि, कलशी, वस्ति, अस्ति, अहि एतेभ्यः शब्देभ्यः तत्र भवः इत्यस्मिन् अर्थे ढञ् इति प्रत्ययः भवति।
अतः दार्तेयं, कौक्षेयं, कालशेयं, तदनन्तरं वास्तेयम्, आहेयम् इत्यादीनि रूपाणि सर्वाणि अपि एतत् सूत्रसम्बद्धानि दृष्टानि। ततः परं ग्रीवाभ्योऽणुच्च इति सूत्रं तत्र अस्माभिः दृष्टं। ग्रीवाभ्योऽणुच इत्यस्मिन् सूत्रे तत्र आदौ तस्य सूत्रस्य अर्थः अस्माभिः दृष्टः, यद्यपि मूले तत्र चाढ्ढञ् इत्येव उक्तं, परन्तु तत्र उक्तमेव यत् ग्रीवाशब्दः यः वर्तते बहुवचनान्तः, तस्मात् शब्दात् तत्र ढञ् इति प्रत्ययः भवति। सम्यक् तत्र ग्रैवेयकं ग्रैवेयम् इति उदाहरणद्वयं सिद्ध्यति, परन्तु अत्र कश्चन विचारः कर्तव्यः अस्ति इति गतपाठे उक्तं। नाम गतपाठे तावत् अस्माभिः प्रकृते सूत्रस्य पदच्छेदः अर्थविवरणं च कृतं तावदेव। तत्र कश्चन विशेषः अपि च सूत्रार्थादिकं तु अधुना अस्माभिः द्रष्टव्यं वर्तते। तत्र गतपाठस्य अन्ते एतत् सूत्रविषये अस्माभिः व्याख्यायाः पङ्क्तयः इत्थं पठिताः। शरीरावयवाच्च इति यतोपवादः, नाम शरीरावयवाच्च इत्यनेन यः यत् प्राप्तः ग्रीवाशब्दात् तस्य अयम् अपवादः भवति, अण अपि च ढञ्। ग्रीवाशब्दोऽयं धमनीसङ्घे वर्तते इति। नाम ग्रीवाशब्दः यः वर्तते सः धमनीसङ्घे वर्तते, नाम बहूनां धमनीनां कश्चन सङ्घविशेषः वर्तते, समूहविशेषः वर्तते, एवं किल। तत्र भोजनधमनी अर्थात् भोजननलिकाविशेषः एकः भवति ग्रीवायां, श्वासनलिकाविशेषः एकः भवति ग्रीवायां, पुनः अन्याः अपि तत्र नलिकाः अथवा नाड्यः अथवा धमन्यः वर्तन्ते, यासां सम्बन्धः ग्रीवातः अधः विद्यमानेन भागेन सह भवति, अपि च ग्रीवातः ऊर्ध्वभागेन सह तासां नाडीनां धमनीनां वा अथवा नलिकादीनां कश्चन सम्बन्धविशेषो भवति। अतः प्रकृते ग्रीवाशब्दः यः वर्तते सः धमनीसङ्घे सङ्घो नाम समूहः, धमनीनां सङ्घः एव अस्ति एषा ग्रीवा, अन्यत् किम् अस्ति, अन्यत् किमपि नास्ति। द्रष्टुं स्थूलाकारः दृश्यते, पृष्ठभागादारभ्य अग्रभागं यावत् द्रष्टुम् एका एव ग्रीवा अस्ति इति भासते, परन्तु अन्तः यदि पश्यामः, शल्यचिकित्सां यदि कुर्मः कस्यचित् अथवा पश्यामः तथा, तर्हि पश्यामः ओह् तत्र तु बह्वीनां धमनीनां सङ्घः नाम समूहः वर्तते। एतावान् विषयः गतपाठे पठितः। अयञ्च त्रयोविंशः पाठः अस्य प्रकरणस्य प्रवृत्तः। अधुना चतुर्विंशः पाठः अस्य प्रकरणस्य आरभ्यते। अस्मिन् चतुर्विंशे पाठे व्याख्यानम् अनुसरन्तः अग्रे गच्छामः। तत्र कथयति, तत्र उद्भूतावयवभेदसङ्घविवक्षायाम्, एवं खलु, नाम ग्रीवा मध्ये ये उद्भूताः अवयवाः सन्ति, एवं खलु, नाम तत्र उद्भूताः नाम तत्र ये वर्तन्ते के अवयवाः, बहवः अवयवाः, भोजननलिका, श्वासनलिका, अन्याः नाड्यः, अस्थीनां च तत्र कश्चन एकः सम्पर्कः शरीरेण सह अथवा जीवातुना सह,
तर्हि कथयति भेदसङ्घविवक्षायां नाम उद्भूताः सन्ति ये अन्तः विविधाः भेदाः वर्तन्ते, ये विविधाः भेदाः, तेषां सङ्घविवक्षायां नाम समूहविवक्षायां बहुवचनान्तात् प्रत्ययः नाम प्रकृते बहुवचनान्तात् प्रत्ययो भवति इति सूचयितुमेव सूत्रे बहुवचनं प्रयुक्तम् ग्रीवाभ्यः इति प्रयुक्तम्। अन्यथा ग्रीवायाः इत्यपि वक्तुं शक्यं, परन्तु प्रकृते ग्रीवाशब्दात् कीदृशात् बहुवचनस्थादेव प्रत्ययः भवतु। तत्र च धमनीसङ्घविशेषः सर्वोऽपि ग्रीवास्थः विवक्षितः इति कृत्वा तत्र बहुवचनं प्रयुक्तं। सम्यक्। अग्रे कथयति तिरोहित अवयवभेदविवक्षायां तु नाम अवयवभेदविवक्षा यदा तिरोहिता भवति नैव सर्वेषामपि अवयवानां तेषाम् एकत्वेन एव परिगणनं क्रियते। ग्रीवा तावदेव श्वासनलिकां भोजननलिकाम् अन्याश्च नाडीः आदाय स्थूलाकारः यः कण्ठे अथवा ग्रीवायां दृश्यमानः वर्तते तत्र अवयवभेदः न विवक्ष्यते, परन्तु एकत्वमेव विवक्ष्यते। तदा तु कथयति एकवचनान्तात् अपि णढयोंस्त एव नाम तादृशविवक्षायां तु एकवचनादपि णढयों प्रत्ययौ भवत एव। सम्यक्। तर्हि विग्रहे एव एकवचनान्तस्य अथवा बहुवचनान्तस्य श्रवणं भविष्यति तावदेव। एवं खलु ग्रीवासुभवम् अपि ग्रैवेयं ग्रैवम् इति भवितुमर्हति। ग्रीवायां भवमपि ग्रैवेयं ग्रैवम् इति भवितुमर्हति। समीचीनम्। अतः ग्रीवाशब्दात् अनेन सूत्रेण यस्मिन् पक्षे ढञ् प्रत्ययः भवति तत्र ग्रीवा ढञ् ए आदेशः आदिवृद्धिः आलोपः ग्रीव् ए आदिवृद्धि ग्रैव् ए ग्रैवेय सु अं पूर्वरूपादिकं विधाय ग्रैवेयम् इति रूपं सिद्धं भवति। अणः पक्षे तु ग्रैवम् इति रूपमपि सिद्धं भवति। आदिवृद्ध्यादिकार्यं सर्वं पूर्ववदेव भवति। समीचीनम्। इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। सम्यक्। अधुना तावत् वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रम् अत्र भवति गम्भीराञ्यः इति। गम्भीराञ्यः इत्यस्मिन् सूत्रे तत्र द्वे पदे स्तः। गम्भीरात् इति एकं पदं पञ्चमी विभक्तेः एकवचनान्तं वर्तते। ञः इति प्रथमा विभक्तेः एकवचनान्तं पदम् अपरं च वर्तते। तत्र भवः इति सूत्रस्य अनुवर्तनं भवति। तेनैव प्रत्ययः परश्च ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे एतत् सर्वमपि अनुवर्तते। ततः अत्र सूत्रार्थः कर्तव्यः। मूले तु सूत्रार्थः नोक्तः, व्याख्यात्रा अपि साक्षात् उदाहरणम् आरभ्यते। अतः सूत्रार्थं वयं स्वयं कर्तुं शक्नुमः, क्लेशो नास्ति। गम्भीर इति सप्तम्यन्तात् शब्दात् तत्र भवः इत्यस्मिन् अर्थे ञ इति प्रत्ययः भवति इति सूत्रस्य अर्थः। ञ इति प्रत्ययस्य य इति यकाराकारयोः सङ्घातरूपः
सङ्घातरूपम् अवशिष्यते। ञ इति वर्णः यः वर्तते तत्तु इत्संज्ञां लभते। इत्संज्ञत्वात् तस्य लोपः भवति। समीचीनम्। अतः तत्र गम्भीर य आदिवृद्धिः गाम्भीर य यस्य चैतन्येन अलोपः गाम्भीर य गाम्भीर्य सु अं पूर्वरूपादिकं विधाय गाम्भीर्यम् इति रूपं सिद्धं भवति। व्याख्याता कथयति ञञ् विधौ तु स्त्रियां प्राचां ष्फतद्धितः इति ष्फः स्यात् इति। नाम यः इति अनुक्त्वा ञञ् इति यदि क्रियेत तर्हि ञञन्तात् प्राचां ष्फतद्धितः इत्यनेन स्त्रीत्वविवक्षायां ष्फप्रत्ययः स्यात्। तर्हि गाम्भीर्यायणिः क्षन्तव्यः गाम्भीर्यायणी इति अनिष्टः प्रयोगः स्यात् स्त्रीलिङ्गे। परन्तु स्त्रीलिङ्गे तावत् गाम्भीर्या इति रूपमेव अपेक्षितम्। एतदर्थं प्रकृते यञ् इति प्रत्ययो नोक्तः, अपि तु ञः इति प्रत्ययः उक्तः इति ञ प्रत्ययकरणे स्वारस्यं वर्तते। समीचीनम्। अग्रे अत्र एकं वार्तिकं वर्तते। तस्य वार्तिकस्य उल्लेखः व्याख्यात्रा न कृतः, परन्तु वयं कुर्मः। कुतः? मूले उक्तं तद्वार्तिकम् अतः। वार्तिकम् एवमस्ति। पञ्चजनादुपसङ्ख्यानम् इति। तत्र वार्तिकस्य पदच्छेदम् आदौ पश्यामः। पञ्चजनात् इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। उपसङ्ख्यानम् इति प्रथमान्तं भवति। तत्र वार्तिकस्य अर्थो नाम पञ्चजन इति शब्दात् तत्र भवः इत्यस्मिन् अर्थे अपि ञ इति प्रत्ययः भवति। नाम पञ्चजनादपि ञ इति प्रत्ययः वक्तव्यः इत्यर्थः। समीचीनं। रूपमुदाह्रियते पाञ्चजन्यम् इति। तस्य विग्रहः इत्थं क्रियते। पञ्चजने भवं पाञ्चजन्यं। पञ्चानां जनानां समाहारः पञ्चजनम् इति वक्तुं शक्यम्। अथवा पौराणिकप्रसङ्गानुसारं पञ्चजनः इत्याख्यः कश्चन दैत्यः। तस्मिन् पञ्चजने भवम् इति विग्रहे सति पञ्चजन इति शब्दात् सप्तम्यन्तात् ञ इति प्रत्ययः पञ्चजन य ञत्वात् आदिवृद्धिः पाञ्चजन य ततः भत्वात् अलोपः पाञ्चजन् य पाञ्चजन्य सुप्रत्ययः अम् तस्य स्थाने ततः पूर्वरूपादिकं विधाय पाञ्चजन्यम् इति रूपं सिद्धं भवति। महाभारतप्रसङ्गे भगवतः श्रीकृष्णस्य शङ्खविशेषस्य नाम पाञ्चजन्यम् इति भवति। ऐतिह्यप्रसिद्धोऽयं विषयः। समीचीनम्। इति एतावान् विशेषः च अस्मिन् वार्तिके भवति। एतद् वार्तिकसहितं च गम्भीरां यः इति सूत्रम् अस्माभिः पठितं। तदधुना वयम् अग्रिमं सूत्रं प्रविशामः। अग्रे तत्र सूत्रं वर्तते अव्ययीभावाच्च इति। अव्ययीभावाच्च इत्यस्मिन् सूत्रे
तत्र द्वे पदे स्तः अव्ययीभावात् इति एकं पदं च इति अपरं पदम् सम्यक् प्रकृतसूत्रं प्रति गम्भीराञ्ञः इत्यस्मात् सूत्रात् ञः इति अनुवर्तते। तत्र भवः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे इति एते अधिकाराः च अत्र लभ्यन्ते। ततः सूत्रार्थः कर्तव्यः। व्याख्यात्रा उच्यते ञ इति शेषः अर्थात् गम्भीराञ्ञः इत्यस्मात् खलु सः अनुवृत्तः अतः। तर्हि अर्थो भवति सप्तम्यन्तात् अव्ययीभावस्थात् प्रातिपदिकात् अर्थात् अव्ययीभावसमासयुक्तात् प्रातिपदिकात् तत्र भवः इत्यस्मिन् अर्थे ञ इति प्रत्ययो भवति इति। सम्यक् तत्र उदाह्रियते। मूले पश्यन्तु परिमुखं भवं पारिमुख्यम् इति। सम्यक् परिमुखम् इत्यत्र तत्र मुखस्य समीपं परिमुखम् अथवा सामीप्यार्थेव परिमुखमिति अव्ययीभावसमासस्थं रूपं सिद्धं भवति। यथा उपकुम्भम् उपकृष्णम् इत्यादिवत्। एषा च व्यवस्था अव्ययं विभक्तिसमीपसंवृद्धि सूत्रपठनवेलायाम् अस्माभिः दृष्टा ज्ञाता। सम्यक् तर्हि परिमुखं भवम् इत्यस्मिन् अर्थे परिमुख इति शब्दात् परिमुखमित्यत्र अव्ययीभावो वर्तते इति कृत्वा परिमुख इति शब्दात् अव्ययीभावाच्च इत्यनेन सूत्रेण ञ इति प्रत्ययो भवति। सम्यक् परिमुख य इति स्थितिः जायते। ततः आदिवृद्धिः पारिमुख य खकारोत्तरवर्तिनः अकारस्य लोपः पारिमुख य पारिमुख्य। ततः सुप्रत्ययः तस्य अं पूर्वरूपादिकं विधाय पारिमुख्यम् इति रूपं भवति सिद्धम्। सम्यक् इति एकं रूपं ज्ञातम्। ततः अत्र विशेषः कश्चन उच्यमानः वर्तते। विशेषो नाम मूले वार्तिकम् अस्ति। किं परिमुखादिभ्य एवेष्यते इति। नाम एषा व्यवस्था का व्यवस्था अव्ययीभावाच्च इति। नाम अव्ययीभावसमासयुक्तात् पदात् तत्र भवः इत्यस्मिन् अर्थे ञः इति प्रत्ययः वक्तव्यश्चेत् तर्हि सर्वविधादपि अव्ययीभावात् ञ इति प्रत्ययो भवति इति नास्ति। कश्चन गणः कल्प्यते परिमुखादिगणः। तस्मिन् गणे ये शब्दाः अव्ययीभावसमासस्थाः पठिताः तेभ्य एव ञ इति प्रत्ययो भवति। तद्गणात् बहिर्भूतेभ्यः शब्देभ्यस्तु अयं
ञ इति प्रत्ययो न भवति। तेभ्यस्तु नाम गणे येन नाम परिमुखादिगणे येन वर्तन्ते तेभ्यस्तु औत्सर्गिकः अण प्रत्यय एव भवति। समीचीनम्। अतः मूले उक्तं पश्यन्तु, परिमुखादिभ्यः एवेष्यते नेह औपकूलः इति। अर्थात् परिमुखादिगणपठितेभ्यः एव अयं ञ इति प्रत्ययः। तर्हि परिमुखादिगणे के शब्दाः पठिताः इति एकवारम् अस्माभिः तत्र पठितानां शब्दानां पाठः श्रोतव्यः अथवा पठनीयः। इति चेत् तत्र परिमुख, परिहनु, पर्योष्ठ, पर्युलूखल, परिसीर, परिसीर, उपसीर, उपस्थूण, उपकलाप, अनुपथ, अनुपद, अनुगंग, अनुतिल, अनुसीत, अनुसाय, अनुसीर, अनुमाश, अनुयव, अनुयूप, अनुवंश, प्रतिशाख, एते केचन एव शब्दाः अस्मिन् गणे कल्प्यन्ते। एकः शब्दः उपकूल इति अव्ययीभावनिष्पन्नः, कूलस्य समीपम् उपकूलं, सः अस्मिन् परिमुखादिगणे न पठ्यते इति कृत्वा तस्मात् तत्र भवः इत्यस्मिन् अर्थे ञः इति प्रत्ययो न भवति, अपि तु अण इत्येव भवति। अतः उपकूल अण, आदिवृद्धिः औपकूल अ, अलोपः औपकूल अ, औपकूल, सुप्रत्ययः सस्यऋत्वविसर्गे सति औपकूलः इति रूपं तत्र भवति सिद्धम्। समीचीनम्। ततः तत्र व्याख्याता किं कथयन्नस्ति इत्यपि एकवारं पश्यामः। कथयति, यद्यपि इदं वार्तिकं भाष्ये न दृष्टं, तत्र इदं वार्तिकं न दृश्यते, एवं खलु, तथापि दिगादिगणपाठानन्तरं परिमुखादिगणपाठसामर्थ्यात् इह अव्ययीभावपदं परिमुखादिपरम् इति गम्यते। सम्यक् पश्यत, अस्माभिः दिगादिभ्यो यत् इति सूत्रं पठितम्, एवं खलु। तत्र कथयति एषः, किं कथयति, दिगादिगणपाठानन्तरं नाम दिगादिगणपाठात् परं परिमुखादिगणपाठसामर्थ्यात्, परिमुखादिगणपाठः पठ्यते दिगादिपाठानन्तरं। क्व पठ्यते एतदर्थं तु गणपाठः एव प्रमाणम् अथवा शरणं। गणपाठसामर्थ्यात् इह अव्ययीभावपदं नाम प्रकृतसूत्रे अव्ययीभावपदं यद्वर्तते तत्पदं परिमुखादिपरमिति गम्यते। एवं खलु, तत्र नाम दिगादिपाठानन्तरं परिमुखादिगणपाठः कृतः, सः परिमुखादिगणस्य पाठः इदं ज्ञापयति यत् प्रकृतसूत्रं नाम अव्ययीभावाच्च इति यत् सूत्रं वर्तते, प्रकृतसूत्रस्थ अव्ययीभावपदं यद् वर्तते तद् सूत्रं परिमुखादिगण
पाठेन सम्बद्धं वर्तते इति। कुतः? यतोहि अष्टाध्याय्यां तावत् परिमुखादिगणम् अभिलक्ष्य अन्यत् भिन्नं विधानं किमपि न कृतं वर्तते। एवं खलु? परिमुखादिगणम् अभिलक्ष्य यदि अन्यत् किमपि विधानं, यथा अव्ययीभावाच्च इति उच्यते, तादृशम् अन्यविधं विधानम् एव यदि नास्ति, तर्हि परिमुखादिगणस्य पठनस्य किं प्रयोजनम्, अथवा तस्य केन विधानेन सम्बन्धः इति चेत्, गणपाठे दिगादिपाठानन्तरं परिमुखादिगणपाठः कृतः इति कृत्वा तत्र दिगादिभ्यो यत् इति सूत्रानन्तरं तत्र अव्ययीभावाच्च इति यत् सूत्रम् अग्रे आगतं वर्तते, तेन सूत्रेण सह अस्य सम्बन्धः भवति। यद्यपि दिगादिभ्यो यत् इति सूत्रस्य अपि च अव्ययीभावाच्च इति सूत्रस्य च मध्ये अन्यानि अपि अस्माभिः सूत्राणि दृष्टानि, वा न वा? धृतिकुक्षी इत्यादि सूत्रं, ग्रीवाभ्योण च इति सूत्रं, गम्भीरान्यः इति च सूत्रम्, एवं खलु? तथापि परिमुखादिगणे परिमुख, परिहनु, पर्योष्ठ इत्यादीनि अव्ययीभावनिष्पन्नानि सूत्राणि खलु पठितानि। अतः तेषां सम्बन्धः निश्चयेन अव्ययीभावाच्च इत्यनेन सूत्रेण सहैव भवति। कुतः? अव्ययीभावप्रकरणे नाम अव्ययीभाव निष्पन्नानि इमानि रूपाणि वर्तन्ते। अतः सम्यक्। अतः अव्ययीभावाच्च इति सूत्रनिर्देशद्वारा साक्षात् यद्यपि गणः न ज्ञायते, तथापि अस्य सूत्रस्य सम्बन्धः परिमुखादिगणेन सह एव अस्माभिः ज्ञेयः। कुतः? यतः तस्मिन् गणे अव्ययीभावनिष्पन्नानि रूपाणि एव सन्ति। अतः सम्यक्। अतः तत्र परिमुखादिभ्यः एवेष्यते इति वार्तिकं तत्र एतम् अर्थं स्पष्टयति, स्पष्टीकरोति। एवं खलु? तदेव व्याख्यात्र अत्र स्पष्टतया उक्तं। यद्यपि इदं वार्तिकं भाष्येन दृश्यते, तथापि दिगादिपाठानन्तरं परिमुखादिगणपाठसामर्थ्यात् इह अव्ययीभावपदं परिमुखादिपरमिति गम्यते इति। न ह्यष्टाध्याय्यां परिमुखादिगणस्य कार्यान्तरम् अस्ति। अव्ययीभावाच्च इत्येकमेव कार्यं तत्र लक्ष्यते, अन्यविधं कार्यं न लक्ष्यते। अतः एतेनैव सूत्रेण परिमुखादिगणस्य सम्बन्धः वर्तते इति। अग्रे च उक्तम् औपकूल इति। तद् व्याख्यातामेव, व्याख्यात्रा उच्यमानं वर्तते तत्र। उपकूलं भवः इत्यर्थः। कथयति? अव्ययीभावत्वेपि परिमुखाद्यनन्तरभावात् न ञः। तदस्माभिः उक्तमेव। उपकूलशब्दः परिमुखादिगणे न पठ्यते, यद्यपि अस्ति सः अव्ययीभावस्थः एव। अतः अस्मात् अव्ययीभावस्थात् समासात् समस्तपदात् ञः इति प्रत्ययो न भवति, अपि तु अणेव भवति इति पूर्वं प्रतिपादितमेव। सम्यक्। अयं विशेषः भवति एतत् सूत्रगतः। सम्यक्। इदानीं वयं तर्हि अग्रिमं सूत्रं प्रविशामः। तत्र 59तमं सूत्रम् अव्ययीभावाच्च इति तृतीयस्य पादस्य। अधुना 60तमं सूत्रम् अस्य एव पादस्य अग्रिमम् अस्ति। अन्तःपूर्वपदाठिङ् इति। तत्र
सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। अन्तः पूर्वपदात् इति एकं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तम्। ततः ठञ् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। एतत् सूत्रं प्रति अव्ययीभावात् इति सूत्रम् अनुवर्तते। तत्र भवः इत्यपि अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाः द्वा शेषे एतत् सर्वमपि अनुवर्तते। तत्र सूत्रार्थः अधुना ज्ञेयः। मूले तावत् अव्ययीभावात् इत्येव उक्तम्। सम्यक्। अतः सूत्रार्थः अस्माभिः कर्तव्यः पूर्णतया। नाम अव्ययीभावसमासयुक्तात् सप्तम्यन्तात् पदात् तत्र तत् सप्तम्यन्तमपि कीदृशं भवेत्? यस्य पूर्वपदम् अन्तर् इति भवेत्। एवं खलु? अन्तः पूर्वपदात्, अन्तः पूर्वपदं यस्य तद् अन्तः पूर्वपदं, तस्मात् अन्तः पूर्वपदात्, एवं रीत्या तस्य विग्रहः कर्तव्यः। सम्यक् बहुव्रीहिः तत्र भवति, अतः अयमर्थः लभ्यते। पुनः उच्यते अव्ययीभावसमासयुक्तात् सप्तम्यन्तात् पदात् तदपि सप्तम्यन्तं तत्पदमपि कीदृशं? यस्य पूर्वपदम् अन्तर् इति भवति, तस्मात् तत्र भवः इत्यस्मिन् अर्थे ठञ् इति प्रत्ययः भवति इति सूत्रस्य अर्थः। सम्यक्। अधुना उदाहरणे प्रविशामः। तत्र उदाहरणं प्रस्तौति मूले। वेश्मनि इति अन्तर्वेश्म इति मूले पश्यन्तु। वेश्मनि इति अन्तर्वेश्मम् इति। तत्र भवम् आन्तर्वेश्मिकम् इति रूपं साधनीयं वर्तते। अन्तर्वेश्मम् इत्यत्र कथयति व्याख्याता? विभक्त्यर्थे अव्ययीभावः। एवं खलु? अव्ययीं विभक्तिसमीपसमृद्धि इत्यादिना विभक्त्यर्थे अव्ययीभावः वर्तते। किं सिद्ध्यति? अन्तर्वेश्मं तत्र स्मारयति पूर्वं पठितां व्यवस्थाम्। अनश्च इति टच्, अनश्च इत्यनेन सूत्रेण टच् इति प्रत्ययः भवति। एवं खलु? यतः अन्नन्तः वेश्मन् इति शब्दः, अतः अन्तर्वेश्मन् टच्, अन्तर्वेश्मन् नस्तद्धिते तेन टिलोपः भवति। अन्तर्वेश्म अन्तर्वेश्म सु अं पूर्वरूपादिकं विधाय अन्तर्वेश्मम् इति रूपं तत्र भवति सिद्धम्। सम्यक्। ततः आन्तर्वेश्मिकम् इति साधनीयम् अधुना। तस्य विग्रहः मूले उक्तः एव। तत्र भवं, तत्र नाम क्व? अन्तर्वेश्मं भवम्। अन्तर्वेश्मम् इति अव्ययं खलु? तर्हि अन्तर्वेश्मन् एवम् अन्तर्वेश्म इति शब्दात् तत्र अन्तः पूर्वपदात् ठञ् इत्यनेन सूत्रेण ठञ् प्रत्ययः। तदेव व्याख्याता कथयति ठञ् इकः, अर्थात् ठस्य एकः इत्यनेन ठकारस्य स्थाने इकादेशः। अन्तर्वेश्म इक सुब्लुक् टिलोपः। तत्र टिलोपः कुतः?
यस्येति चैतन्येन अकारलोपः खलु वक्तव्यः वा न वा? टिलोपप्रसङ्गस्तु ततः पूर्वमासीत्, अतः अलोपः इति वक्तव्यम् अत्र। यतः वयं तत्र भवः इत्यनेन अन्तःपूर्वदात् ठञ् इत्यनेन ठञम् अन्तर्वेश्मन् इति शब्दात् न कुर्वन्तः स्मः। अन्तर्वेश्म इति तत्र अन्नन्तात् कुर्वन्तः स्मः, अव्ययीभावान्तात् कुर्वन्तः स्मः इति स्मर्तव्यम्। सम्यक् आदिवृद्धि आन्त्रवेश्म इक अलोपः आन्त्रवेश्म इक आन्त्रवेश्मिक सुप्रत्ययः अम् अर्थात् सोः अम् पूर्वरूपादिकं विधाय आन्त्रवेश्मिकम् इति रूपं तत्र भवति सिद्धम्। सम्यक् अग्रे रूपं दत्तम् आन्तर्गणिकम्। कथयति गणे इत्यन्तर्गतम्। अत्रापि विभक्त्यर्थे अव्ययीभावः वर्तते। यथा हरौ इति हरौ अधिहरि इति कथयामः खलु। अतः प्रकृते गणे अन्तर्गणम् अर्थात् लौकिकविग्रहः गणे इति अस्ति। अव्ययीभावसमासनिष्पन्नं रूपम् अन्तर्गणम् इति अस्ति। तत्र भवं कथयति अन्तर्गणं भवम् इत्यर्थः। तत्र भवम् इत्यर्थः अर्थात् तत्र भवम् इत्यस्मिन् अर्थे अन्तर्गण इति शब्दात् ठञ् प्रत्ययः ञत्वात् आदिवृद्धिः आन्तर्भव ठ इक इक इति आदेशः इक इति आदेशः कर्तव्यः आदौ। अन्तर्भव इक आदिवृद्धि आन्तर्भव इक अलोपः आन्तर्भव इक आन्तर्भविक क्षन्तव्यः आन्तर्गण इति शब्दः आन्तर्भव इति न आन्तर्गण इति आन्तर्गण इक आन्तर्गणिक सु अम् पूर्वरूपादिकं विधाय आन्तर्गणिकम् इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः सूत्रस्थः विषयः सम्पन्नः वार्तिकम् एकम् अत्र पठ्यते। तच्च वार्तिकं भवति एवम्। अध्यात्मादेष्ठञ्ष्यते इति। वार्तिकस्य पदच्छेदं यदि पश्यामः अध्यात्मादेः तत्र अध्यात्मादिगणपठितेभ्यः शब्देभ्यः अथवा अध्यात्मादिगणपठितात् शब्दात् भवार्थे ठञ् इति प्रत्ययो भवति। ठञ्ष्यते न ठञ् प्रत्ययः तत्र इष्यते अभीष्टः वर्तते प्रयोगानुसारम्। सम्यक् ञकारस्य इति संज्ञा भवति ठ इति अवशिष्यते। तस्य इकादेशः भवति इति वयं जानीमः। तत्र एकः प्रयोगः मूले प्रदीयते रूपं किम् अध्यात्मं भवम् आध्यात्मिकम् इति। समीचीनं। तत्र अध्यात्मम् इत्यस्य लौकिकविग्रहः कथम् आत्मनि तदेव व्याख्याता कथयन् अस्ति। पश्यन्तु आत्मनि इति अध्यात्मम् एवं खलु। यथा तदेव हरौ अधिहरि एवमेव आत्मनि अध्यात्मम् इति। तत् अत्र तदेव अध्यात्म इति शब्दात् सप्तम्यन्तात् अध्यात्मं भवम् इति खलु उक्तं। तत्र अध्यात्मम् इति सप्तमी अस्ति। अध्यात्मन् अन् वर्तते अतः अन्नन्तत्वात् प्रकृते समासान्तः टच् यथा पूर्वं बोध्यः पठितः वर्तते अव्ययीभावप्रकरणे च अस्माभिः।
अतः अध्यात्म अध्यात्म एतस्मात् तत्र भव इत्यस्मिन् अर्थे अध्यात्मादेष्ठैंष्यते इत्यनेन वार्तिकेन ठञ् प्रत्ययः ङित्वात् आदिवृद्धिः आध्यात्म इक भत्वात् अलोपः आध्यात्म इक आध्यात्मिक तदनन्तरं सु अं पूर्वरूपादिकं विधाय आध्यात्मिकम् इति रूपं तत्र भवति सिद्धम्। सम्यक्। तत्र यद्यपि प्रकृतेन प्रदत्तं परन्तु तत्र आध्यात्मिकम् इति तु आध्यात्मिकम् इति साधितं खलु सत्यम्। इदानीम् अन्यानि अपि रूपाणि अत्र साधनीयानि वर्तन्ते, सत्यम् अग्रे प्रदत्तानि वर्तन्ते। एतावत् आध्यात्मिकम् इति साधितम् अग्रे आधिदैविकम् आधिभौतिकम् ऐहलौकिकं पारलौकिकम् इत्यादीनि अपि रूपाणि साधनीयानि वर्तन्ते। अध्यात्मादिगणः च तत्र पठनीयः वर्तते, परन्तु तदर्थम् अग्रे उभयपदवृद्धेः अपेक्षा अस्ति। अतः उभयपदवृद्धिविधायकं सूत्रान्तरम् अधुना एकम् अत्र पठ्यमानम् अस्ति। सम्यक्। तच्च सूत्रं वर्तते एवम्। अनुशतिकादीनां च इति। एतेन सम्बन्धः वार्तिकस्य अस्ति, कस्य अध्यात्मादेष्ठैंष्यते, परन्तु अग्रिमाणि यानि रूपाणि साधनीयानि तेभ्यः एषा उभयपदवृद्धिः अस्माभिः ज्ञातव्या एव। सम्यक्। ततः आदौ पदच्छेदं पश्यामः। अनुशतिकादीनां सप्तमी विभक्तेः क्षन्तव्यः षष्ठी विभक्तेः बहुवचनान्तम् इदं रूपं भवति। च इति अव्ययपदं भवति। प्रकृतसूत्रं प्रति हृदभगसन्धन्ते पूर्वपदस्य च इत्यस्मात् सूत्रात् पूर्वपदस्य इत्यनुवर्तते। व्याख्याता च किं कथयति? अस्तु, प्रकृते अनुशतिकादीनाम् इत्यस्य विग्रहो भवेत् आदौ। अनुशतिकः आदिः येषां ते अनुशतिकादयः तेषाम् अनुशतिकादीनाम् एवं च प्रकृते बहुव्रीहिः ज्ञेयः। सम्यक्। अस्तु, तर्हि किं किम् अनुवर्तते? व्याख्याता किं कथयति? आदिवृद्धिप्रकरणे उत्तरपदस्य पूर्वपदस्य च इत्यधिकारे इदं सूत्रम्। आदिवृद्धिप्रकरणे तत्र उत्तरपदस्य इति उच्यते खलु, पूर्वपदस्य इत्यपि उच्यते। अतः तयोः द्वयोः अपि अधिकारः अत्र वर्तते। तदेव हृदभगसन्धन्ते पूर्वपदस्य इत्यस्मात् पूर्वपदस्य तद्धितेषु चामादेः इति अनुवर्तते। उत्तरपदस्य इति अधिकारस्तु अस्ति एव। तत्र मृजेर्वृद्धिः इत्यस्मात् वृद्धिः अचोण्यणिति इति च सूत्रं किति च इति च सूत्रं प्रकृते अनुवर्तते। इदं सर्वमपि तत्र वृद्धिप्रकरणस्य विधानम् अस्माभिः बुद्धौ स्थापनीयम्। आदिपदवृद्धिप्रकरणस्य अथवा उभयपदवृद्धिप्रकरणस्य तद् अनुवृत्त्यादिकं सर्वम् अस्माभिः बुद्धौ स्थापनीयम् इत्यर्थः। समीचीनम्। ततः सूत्रार्थं पश्यामः। तदेव व्याख्याता कथयति तदाह एषामिति। मूले पश्यन्तु। येषां केषाम् अनुशतिकादीनाम् इति। अनुशतिकादिः कश्चन गणः एव वर्तते।
एवं खलु। तस्मिन् गणे ये ये शब्दाः भवन्ति तेऽपि पठनीयाः वर्तन्ते, तेऽपि अग्रे चर्चयिष्यन्ते। सद्यः अत्र सूत्रार्थं पश्यामः। किं कथयति? येषाम् उभयपदवृद्धिः स्यात् नीति अणिति किति च, नाम अनुशतिकादिगणे ये शब्दाः पठिताः वर्तन्ते तस्मिन् गणे पठितेषु तस्मिन् गणे पठितानां शब्दानाम् उभयपदवृद्धिः, नाम पूर्वपदवृद्धिरपि भवति उत्तरपदवृद्धिरपि भवति इत्यर्थः। यद्यपि ग्रन्थकारः अन्यान् शब्दान् कदाचित् अग्रे पठेत्, परन्तु अस्माकं पुरतः प्रसङ्गानुरोधेन अनुशतिकादीनाम् इति गणः उपस्थितः एव वर्तते इति कृत्वा अस्मिन् गणे विद्यमानान् शब्दान् वयम् एकवारम् अत्रैव पठामः। अत्र शब्दाः एवं पठिताः: अनुशतिका, अनुहोड, अनुसंवरण, अनुसञ्चरण, अनुसंवत्सर, अंगारवेणु, असिहत्य, अस्य हत्या, अस्य हेति, वध्योग, पुष्करसद्, अनुहरत्, कुरुकत, कुरुपञ्चाल, उदकशुद्ध, इहलोक, परलोक, सर्वलोक। पश्यन्तु, इहलोक इत्यादिषु तु विशेषेण अवधानं कुर्वन्तु, यतः इमानि उदाहरणानि अत्र वक्ष्यन्ते। पुनः वदामि: इहलोक, परलोक, सर्वलोक, सर्वपुरुष, सर्वभूमि, प्रयोग, परस्त्री। ततः गणसूत्रमस्ति राजपुरुषात् ष्यञ्। तदनन्तरं सूत्रनड इति अनुशतिकादिः। अग्रे तत्र उच्यते गणपाठे आकृतिगणो यं, नाम अयम् आकृतिगणः वर्तते। तेन अग्रे कथयति अधिगम, अधिभूत, अधिदेव, चतुर्विद्या इत्यादयः अपि अन्ये विज्ञेयाः इति तत्र सम्पादकेन केनचन गणपाठकथनवेलायाम् उक्तं वर्तते। भवतु न। एवं तर्हि अनुशतिकादिगणः अस्माभिः सकृत् ज्ञातः, पठितः। इदानीं तत्र व्याख्याता अग्रे किं कथयति? उदाहरणं प्रस्तौति। आधिदैविकम् इति। तर्हि तत्र आधिदैविकम् इत्यस्य विग्रहं दर्शयति व्याख्याता। देवेषु इति अधिदेवम्, अथवा देवे इति अधिदेवम् अविभावः वर्तते विभक्त्यर्थे। तत्र भव, नाम अधिदेवं भवन् इत्यस्मिन् अर्थे ठञ्, केन? अध्यात्मादेष्ठञ्ष्यते इत्यनेन। अतः अधिदेव ठञ्। एवं खलु। आदिवृद्धिः इकादेशः आदिवृद्धिः अलोपः। तत्र आदिवृद्धिः न, क्षन्तव्यः, अनुशतिकादिनां च इत्यनेन उभयपदवृद्धिः, नाम अधि इत्यस्य अकारस्यापि वृद्धिः, देव इत्यस्य एकारस्यापि वृद्धिः। अतः आधिदैव इति। आधिदैव इक, आधिदैविक इति रूपं तत्र सिद्धं भवति। अग्रे च उक्तं ठञ् उभयपदवृद्धिः इति। तदस्माभिः कृतमेव। एकमिदमुदाहरणं। ततः अग्रे उक्तम् आधिभौतिकं। सम्यक्। तस्य विग्रहं प्रस्तौति। किं कथयति? भूतेषु तावदेव इति अधिभूतं। सम्यक्। तत्र भूतेषु अथवा भूते इत्यपि विग्रहः कर्तुं शक्यते। अधिभूतम् इत्यत्र अव्ययीभावः भवति, वयं जानीमः। अधिभूत इति शब्दात् ठञ् प्रत्ययः, केन? अध्यात्मादेष्ठञ्ष्यते। अनुशतिकादिनां च इत्यनेन उभयपदवृद्धिः।
तदेव कथयति व्याख्याता अग्रे। तत्र भवं नाम अधिभूतं भवम् इति विग्रहे तत्र तदेव अग्रे अस्माभिः यत्र उभयपदवृद्धिः कर्तव्या। अधित्यस्य अभूत् इत्यस्य ऊकारस्य च वृद्धिः। आ औ इति क्रमशः वृद्धिः। अतः आदिभौत इक अलोपः। आदिभौत इक आदिभौतिक सुप्रत्ययः सस्यरुत्तविसर्गे सति आधिभौतिकं नैव सस्यरुत्तविसर्गे इति न सु इत्यस्य अं पूर्वरूपादिकं विधाय आधिभौतिकम् इति रूपं तत्र सिद्धं भवति। सम्यक्। अग्रिमं रूपं दत्तं पारलौकिकम् इति। एवं तत्र विग्रहः कथं परलोके व्याख्याता कथयति परलोके भवम्। परन्तु परलोके भवम् इति सत्यं, परन्तु आम् तत्र सत्यं तत्र अव्ययीभावः नास्ति। तत्र टीकायां वम् इति जातमस्ति, तत्र भकारोपि योजनीयः। परलोके भवम् इति वक्तव्यम्। परश्चासौ लोकश्च परलोकः, तत्र कर्मधारय एव। अध्यात्मादिगणे पठितः अयं शब्दः, अतः अस्मात् शब्दादपि ठञ् प्रत्ययः। अतः परलोकठञ् आदिवृद्धिः, नैव उभयपदवृद्धिः। पारलौक इक अलोपः, पारलौक इक पारलौकिक सुप्रत्ययः सस्यरुत्तविसर्गे सति पारलौकिकः इति रूपं भवति तत्र सिद्धम्। सम्यक्। ततः अग्रे किं कथयति व्याख्याता सर्वत्र ठञ् उभयपदवृद्धिः इति। मूले च उक्तं किम् अध्यात्मादिः आकृतिगणः, तत्तु स्पष्टमेव। नाम अत्र अन्येपि गणाः अन्येपि शब्दाः भवितुम् अर्हन्ति। अतः तादृशान् प्रयोगान् यदि वाङ्मये पश्येम यत्र उभयपदवृद्धिः दृश्यते, परन्तु साक्षात् अनुषदिकादिगणे तेषां पाठो न दृश्यते, अतः अनुषदिकादिगणस्य वा आध्यात्मादेः गणस्य वा तत्र आकृतिगणत्वात् अध्यात्मादिगणः अनुषदिकादिगणे एव अन्तर्भवति इति कृत्वा तत्र उभयपदवृद्धिविधानम् अस्माभिः कर्तुं विधातुं वा शक्यते। समीचीनम्। एतावान् विशेषः एतत् सूत्रगतः भवति। नाम अनुषतिकादीनां च इत्यपि अध्यात्मादेष्ठैंष्यते इत्यपि। वस्तुतः अध्यात्मादेष्ठैंष्यते इति वार्तिकं तु अन्तःपूर्वपदाठैं इत्यत्र अस्माभिः पठितम्। अतः मिथः अत्र सूत्रस्य वार्तिकस्य अथवा तत्र उभयपदवृद्धिविधायकस्य सूत्रस्य मिथः कश्चन सम्बन्धः अत्र भवति। समीचीनम्। अग्रिमं सूत्रं यद् वर्तते तस्मिन् किञ्चित् विचाराः अधिकाः वर्तन्ते। नाम अस्मिन् कालांशे वयं तत् सूत्रं न प्रविशामः, यतः तत्र विचारणीयाः अंशाः अन्येपि वर्तन्ते। अतः अद्यतनकालांशे तावत् गम्भीरान्यः इति एकम् अव्ययीभावाच्च इति नैव पञ्चजनादुपसङ्ख्यानमिति वार्तिकम् अव्ययीभावाच्च इति सूत्रं परिमुखादेभ्य एव इष्यते इति वार्तिकं, पुनश्च अन्तःपूर्वदाठञ् इति अध्यात्मादेष्ठञ्ष्यते अनुषतिकादीनाञ्च इति एतावन्तमेव विषयम् अद्यतनपाठस्य अत्रैव उपसंहरामः। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च तद्धितेषु शैषिकप्रकरणस्यास्य अस्माकं क्रमे 24 एषः पाठः सम्पन्नतां गतः। तावदेव।